पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपते त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात्। तावेव सूर्यतां तद्वद्धिकारं तथैन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च। तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च। ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः। हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः। महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम्। तयास्माकं वरो दत्तो यथापत्सु स्मृताखिला भवतां नाशयिष्यामि तत्।